Namaste devotees. Today it is Narasimha Jayanti. That is the day when Lord Narasimha appeared on this earth. Hence, today let's listen to a very powerful Narasimha mantra. The speciality of this mantra is that this mantra is told by Lord Narasimha himself. Today, by worshipping Lord Narasimha with devotion and listening to this mantra with utmost devotion and faith towards Lord Lakshmi Narasimha for complete 108 times, negative energies will not come near devotees. Problems created by enemies will be destroyed and miseries will run away from the life of devotee. Now, let's listen to this very powerful Narasimha Jayanti mantra. Before that, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Mama prinata ayushman darshanam durlabham hi me. Mama prinata ayushman darshanam durlabham hi me. Mama prinata ayushman दर्शनं दुर्लभं हि मे। ममा प्रीणत आयुष्मन् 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 दर्शनं दुर्लभं हि मे। ममाप्रीणत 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 आयुष्मन्। दर्शनं दुर्लभं हि मे। ममाप्रीणत आयुष्मन् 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 दर्शनं दुर्लभं हि मे।